नमस्कार स्वागतमत्र भवतां सर्वेषां अस्मिन् संस्कृतौ वार्ता प्रसारणे अहमस्मि सुनील जोशी संप्रति अद्यतन वार्ताः डॉक्टर प्रधानमंत्री मनमोहन सिंह उच्च प्रतिरक्षा प्रबंधने सम्यक संरचनस्य आवश्यकतां सबलं ख्यापितवान् शुक्रवासरे नवदिल्ल्यां संयुक्त प्रतिरक्षा नायको सम्मेलनं संबोधयन् डॉक्टर सिंहो अब्रवीत् यत् सीमित संसाधनानां मध्ये दीर्घावधिका योजना विरचनीया प्रधानमन्त्रिणा प्रोक्तं यत् राजनेतारः सेना सम्बद्धा अनुशंसां सम्यक् रीत्या विचारयन्ति तेन सैन्यनायकाः विश्वविद साहाय्य उपपादनार्थं समाश्वासिताः प्राकृतिक आपत्काले सुरक्षा साहाय्य कार्येषु सेनानां भूमिका तेन प्रशंसिताः मध्यप्रदेश विधानसभा निर्वाचनानां कृते नैर्वाचनिक प्रचाराभियानं गतसायं समाप्तिं गतम् त्रिंशद अधिक द्विशत आसनानां कृते मतदानं सोमवासरे भविष्यति अपरतः मिजोरम राज्ये अपि नैर्वाचनिक प्रचाराभियानं अद्य सायं संपन्नताम् एष्यति प्रायः षड् अधिक षड् लक्ष मतदातारः स्वीय मतदान प्रयोक्ष्यन्ति चत्वारिंशत् विधानसभा आसनानां कृते द्विचत्वारिंशत् अधिक शतं प्रत्याशिनः नैर्वाचनिक स्पर्धांगणे वर्तन्ते निर्वाचन आयोगेन आम आदमी पार्टी इति दल सम्बद्धस्य ध्वन्यंकनस्य अन्वीक्षणम् आरब्धमस्ति आयोगेन प्रोक्तं यत् प्रकरणे अस्मिन् सम्बद्धं ध्वन्यंकनं प्राप्तमस्ति अपि च अन्वीक्षण कार्यं विधीयते प्रवर्तमाने शताब्दे अष्टमे वर्षे दुरापन्ने मतार्थं धनदान विषयके कैश फॉर वोट इति प्रकरणे दिल्ल्याः अन्यतम न्यायालयेन समाजवादी दलस्य प्राक्तनः महासचिवः अमर सिंहः लालकृष्ण आडवाणी महोदयस्य प्राक्तनः सहायकः सुधीर कुलकर्णी भाजपा दलीयं सांसद द्वयं च निर्दोषिनः प्रमाणिताः विशेष न्यायमूर्तिः नरोत्तम कौशलः अमर सिंह कुलकर्णी सुधींद्रो अतिरिच्य अशोक अर्गलः फगन सिंह कुलस्ते चेतु भाजपा सांसदौ अपि निरपराधिनौ प्रमाणीकृतवान् एताभ्यां सहैव प्राक्तनः भाजपा सांसदः महावीर सिंह भगौरा कार्यकर्ता सोहेल हिंदुस्तानी चापि आपराधिक षड्यंत्र आरोपात् निर्दोषिणौ प्रमाणितौ तहलका इति वार्ता पत्रिकायाः प्रकाशकं प्रमुख संपादकं च वरिष्ठ पत्रकारं तरुण तेजपालं विरुद्ध्य सहकर्मिण्याः बलात्कार प्रयास यौनोत्पीडन अपेक्षाधारेण गतदिने गोवा आरक्षिबलेन प्राथमिकी पञ्जीकारितास्ति अस्याः घटनायाः अन्वीक्षणार्थं अधिकारीणां वृन्दमेकं दिल्लीं प्रेषितमस्ति गृहराज्यमंत्री आर पी एन सिंह अब्रवीत यत् तस्य मंत्रालयेन प्रकरणे अस्मिन् विस्तृतं विवरणं प्रस्तोतुं गोवा प्रशासनम् आदिष्टमस्ति अत्रांतरे तरुण तेजपालेन भणितं यत् असौ रक्षीबलाय पूर्णं सहयोगं प्रदास्यति युगपदेव तेन क्षमायाचनम् अपि प्रार्थितम् महर्षि सांदीपनी राष्ट्रीय वेद विद्या प्रतिष्ठानस्य सहयोगेन झारखंड राज्ये रांची विश्वविद्यालयस्य संस्कृत विभागेन बहुशास्त्रो विशारदस्य राष्ट्रपति पुरस्कार सम्मानितस्य प्रोफेसर चंद्रकांत शुक्लस्य संरक्षणे समायोजितायाः त्रिदिवसीय राष्ट्रीय वैदिक संगोष्ठ्याः द्वितीये दिवसे गतदिने विविधेषु सुबुधक्षेत्रेषु प्रायः पञ्चाशत् शोधपत्राणि प्रस्तुतानि अन्यतमस्य शोधसत्रस्य अध्यक्षः दिल्ली विश्वविद्यालये आचार्यः डॉक्टर चंद्रभूषण झाः महोदयस्य आध्यक्षे प्रवर्तिते शोधपत्र प्रस्तुति सत्रे तिरुपति पुरी भुवनेश्वरौ रांची नैनीताल जमशेदपुरादि नगरेभ्यः समागताः विद्वांसः वेदानां विविध विषयान् परिशीलितवन्तः संगोष्ठी संयोजिका डॉक्टर नीलिमा पाठकौ सूचयति यत् सायंकाले समायोजिते काव्यसंध्या नाम्नि कार्यक्रमे डॉक्टर रामाशीष पांडेय प्रोफेसर प्रफुल्ल कुमार मिश्र प्रमुखाः कवयः स्वीयेः संस्कृत काव्येः श्रोत्रीणां चेतांसि नितरां रंजितवन्तः अद्य इयं गोष्ठी सम्पन्नताम् एष्यति अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतौ वार्ता प्रसारणमेतत् श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः भवेत् तावच्छुभं मङ्गलम्